संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम उपसर्ग सहित धातुओं के लंग लकार रूपों के बारे में विशेष अभ्यास किया। इस पाठ में उसका स्मरण करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। पूर्वतन पाठे वयं लङ्लकार विषये अभ्यासं कृतवन्तः। तथैव उपसर्ग सहित धातूनां रूपाणि कथं भवन्ति, लङ्लकारे तेषां प्रयोगः कथम् इत्यपि ज्ञातवन्तः। इदानीं पुनः तस्य स्मरणं कृत्वा अग्रे गच्छामः। अत्र पश्यन्तु, अत्र कानिचन वाक्यानि सन्ति। अहं तानि पठामि। कृषिकः सर्पं प्राहरत्, गुरुः शिष्यम् उपादिशत्, माला पेटिकाम् उदघाटयत्, जननी आसने उपाविशत्, गृहिणी दीपान् प्राज्वालयत्। अत्र सर्वत्र वाक्येषु उपसर्ग सहित धातूनां लङ्लकाररूपाणि प्रयुक्तानि सन्ति। इदानीं तस्मिन् विषये एव नूतनम् एकम् अभ्यासं कुर्मः। अहम् उपसर्ग सहित धातोः लट् रूपं वदामि। एका उपसर्गं पृथक् कृत्य लङ् रूपं वदति, अपरा सन्धिं कृत्वा पूर्णं रूपं वदति। यथा निपतति, नि अपतत्, अन्या वदति न्यपतत्। परिहरति, परि अहरत्, पर्यहरत्। एतेन क्रमेण भवन्तः रूपाणि वदन्तु। अवनमति, निर्गच्छति, निरगच्छत्। समीचीनम्। अतिक्रामति, अति अक्रामत्, अत्यक्रामत्। अधिवसति, अधि अवसत्, अध्यवसत्, अध्यवसत्, अध्यवसत्। समीचीनम्। प्रतिवदति, प्रति अवदत्, प्रत्यवदत्, प्रविशति, प्राविशत्, प्राविशत्। समीचीनम्। उपसर्ग सहित धातुओं के लंग लकार रूपों के बारे में और एक अभ्यास आपने देखा। अनयोः लङ्लकाररूपे कश्चन विशेषः अस्ति। अङ्गीकरोति, अङ्ग्यकरोत्। स्वीकरोति, स्व्यकरोत्। एवं रूपाणि भवन्ति। इदानीम् अस्य प्रयोगः कथं करणीयः इति अहं कानिचन वाक्यानि वदामि। यथा भवान् मम विचारम् अङ्गीकरोति, भवान् मम विचारम् अङ्ग्यकरोत्, भवान् सूचनाम् अङ्गीकरोति, भवान् सूचनाम् अङ्ग्यकरोत्। बालकः पुस्तकं स्वीकरोति, बालकः पुस्तकं स्व्यकरोत्। अहं फलं स्वीकरोमि, अहं फलं स्व्यकरवम्। अङ्ग्यकरोत्, अङ्ग्यकुर्वन्।
अंग्यकरवम् अंग्यकरवाम, स्व्यकरोत् स्व्यकुर्वन्, स्व्यकरवम् स्व्यकरवाम। एवं विशिष्टानि रूपाणि भवन्ति। एतेषां रूपाणां प्रयोगे अधिकम् अवधानम् आवश्यकम्। अंगीकरोति, स्वीकरोति, इनका लंग लकार रूप में थोड़ा सा परिवर्तन है, यह भी आपने देखा। वयम् एतावत् पर्यन्तं लंग लकार रूपाणां प्रयोगं ज्ञातवन्तः। तस्मिन् अर्थे तवतु प्रत्ययान्तानां रूपाणाम् अपि प्रयोगः कर्तुं शक्यते इति बहुपूर्वं ज्ञातवन्तः। तानि च रूपाणि भवन्ति यथा गतवान् गतवन्तः, पठितवान् पठितवन्तः, कृतवान् कृतवन्तः। स्त्रीलिङ्गे पठितवती पठितवत्यः, कृतवती कृतवत्यः, गतवती गतवत्यः। नपुंसकलिङ्गे गतवत् गतवन्ति, कृतवत् कृतवन्ति। एवं रूपाणि भवन्ति। तेषां प्रयोगः कथम् इत्यपि ज्ञातवन्तः। इदानीमेकम् अभ्यासं कुर्मः। अत्र लङ्लकारस्य रूपं प्रयुक्तम् अस्ति। भवन्तः तवतु प्रत्ययान्तरूपं योजयित्वा वाक्यानि वदन्तु। यथा सः शिलाम् अक्षिपत्, सः शिलां क्षिप्तवान्। योजयित्वा वदन्तु। माधवः भित्तिम् अस्पृशत्, सेविकाः सस्यम् असिञ्चन्, सिक्तवत्यः। पूर्णं वदन्तु। अग्निः गृहम् अदहत्, कृषकः धेनुम् अपालयत्, अहं दुरभ्यासम् अत्यजम्, गुरुः धर्मम् अबोधयत्। भवती वदतु। गुरुः धर्मं बोधितवान्, सा वस्त्रम् अस्थापयत्, सा वस्त्रं स्थापितवती, मार्जाराः मूषकम् अखादन्, मार्जाराः मूषकं खादितवन्तः, भवान् देवम् अनमत्, भवान् देवं नतवान्, कविता विषयम् अवदत्, कविता विषयम् उक्तवती, उक्तवती, कविता विषयम् उक्तवती, ताः वाहनम् अचालयन्, ताः वाहनं चालितवत्यः। लंग लकार का प्रयोग जहाँ किया जाता है वहाँ तवतु प्रत्ययान्त का भी प्रयोग हो सकता है। यह भी आपने अभी तक देखा। लकार श्रृंखलायां वयमिदानीम् अन्यमेकं लकारं पश्यामः। यथा वर्तमानकालार्थे लट्लकारः तथा भविष्यत्कालार्थे लृट्लकारः प्रयुज्यते। भविष्यत्कालार्थे कः लकारः? समीचीनं। वयं भविष्यत्कालस्य रूपाणि कथं भवन्ति इति जानीमः एव। यथा गच्छति गमिष्यति, भवति भविष्यति, करोति करिष्यति। नायकः अग्रे अग्रे गमिष्यति, नटी नृत्यं करिष्यति, सेवकाः मार्जनं करिष्यन्ति। एतादृशानि वाक्यानि भवन्तः वदन्ति वा? भवती वदतु। श्वः परीक्षा भविष्यति, समीचीनम्। आवां शिक्षिके भविष्यावः, बालकाः मोदकं खादिष्यन्ति। उत्तमम्। एषा किमपि न करिष्यति,
वयं देवं स्मरिष्यामः स्मरिष्यामः पुनः वयं देवं स्मरिष्यामः अहं वित्तकोशं गमिष्यामि समीचीनम् वयं गीतं पठिष्यामः वयं गीतां पठिष्यामः वयं गीतां पठिष्यामः सः कार्यं करिष्यति अहं कार्यालये कार्यं करिष्यामि उत्तमम् अहं संस्कृतेन वदिष्यामि वयम् उद्याने विहरिष्यामः शिक्षिका पाठं पाठयिष्यति केषाञ्चित् धातूनां रूपाणि किञ्चित् विशिष्टानि सन्ति तानि रूपाणि कानि इति अस्मिन् अवसरे जानीमः अहं पाठयामि पिबति पास्यति वदन्तु पश्यति द्रक्ष्यति नमति नंस्यति क्रीणाति क्रेष्यति जानाति ज्ञास्यति शृणोति श्रोष्यति पृच्छति प्रक्ष्यति प्रक्ष्यति नयति नेष्यति त्यजति त्यक्ष्यति निर्माति निर्मास्यति शक्नोति शक्ष्यति शक्ष्यति गृह्णाति ग्रहीष्यति लिखति लेखिष्यति मिलति मेलिष्यति रोदिति रोदिष्यति शक्नोति शक्ष्यति शक्ष्यति इदानीम् एकं विशिष्टम् अभ्यासं कुर्मः अत्र काचित् महिला अस्ति एषा आसन्नप्रसवा अस्ति एषा किं किं चिन्तयेत् मम शिशुः भविष्यति शिशुः उच्चैः रोदिष्यति सः क्षीरं पास्यति इदानीं भवन्तः ऊहां कृत्वा वदन्तु भवती वदतु सः विद्यालयं गमिष्यति सः संस्कृतं ज्ञास्यति उत्तमम् सः प्रश्नं प्रक्ष्यति सः सर्वं कर्तुं शक्ष्यति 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 सः सर्वं कर्तुं शक्ष्यति सः सर्वं कर्तुं शक्ष्यति सः IAS परीक्षां लेखिष्यति सः दुर्गुणं त्यक्ष्यति उत्तमम् सः विवाहं करिष्यति समीचीनम् लकार श्रृंखला में आगे है रुट लकार। भविष्य काल का अर्थ में इसका प्रयोग किया जाता है। रुट लकार में रूप कैसे बनते हैं, उनका प्रयोग कैसे होता है, यह सब अभी तक आपने जान लिया होगा। अगले पाठ में हम इसके बारे में और अभ्यास करेंगे। वयमिदानीम् एकं सुभाषितं शृणुमः।
क्षयिणी क्रमेण आरंभ गुर्वी क्षयिणी क्रमेण लघ्वी पुरा वृद्धिमती च पश्चात् लघ्वी पुरा वृद्धिमती च पश्चात् दिनस्य पूर्वार्ध परार्ध भिन्ना दिनस्य पूर्वार्ध परार्ध भिन्ना छायेव मैत्री खल सज्जनानां खल सज्जनानाम् आरंभ गुर्वी क्षयिणी क्रमेण लघ्वी पुरा वृद्धिमती च पश्चात् दिनस्य पूर्वार्ध परार्ध भिन्ना छायेव मैत्री खल सज्जनानां छायेव मैत्री खल सज्जनानाम्। अस्मिन् सुभाषिते दुर्जनस्य सज्जनस्य च स्नेहः वर्णितः अस्ति। दुर्जनस्य मैत्री आरम्भगुर्वी भवति। यथा प्रातःकालस्य छाया आरम्भे अधिका भवति, पश्चात् न्यूना न्यूना भवति। एवमेव दुर्जनस्य स्नेहः अपि आरम्भे गुरुः भवति, गच्छता कालेन लघुः भवति। परन्तु सज्जनस्य स्नेहः अपराह्नकालिकी छाया इव भवति। अपराह्णे छाया आरम्भे लघ्वी चेदपि अनन्तरं दीर्घा एव भवति। एवमेव सज्जनस्य मैत्री अपि आरम्भे लघ्वी चेदपि अनन्तरं वृद्धिमती भवति। एवं दुर्जनसज्जनयोः मैत्री बहु समीचीनतया अत्र वर्णिता अस्ति। इस सुभाषित में दुर्जन और सज्जनों की मैत्री कैसी होती है यह वर्णित किया गया है। दुर्जनों की मैत्री प्रभात काल की छाया के जैसे आरंभ में विशाल और समय जाने के पश्चात छोटी होती है, लेकिन सज्जनों की मैत्री तो अपराह्नकालीन छाया के जैसे आरंभ में छोटी होते हुए भी समय बीत जाने से बढ़ती जाती है। अधुना एकां कथां वदामि। घर्मकालः आसीत्। कश्चन यात्रिकः मार्गे गच्छति स्म। चलित्वा चलित्वा श्रान्तः सः एकस्य वृक्षस्य अधः उपविष्टवान्। सः न ज्ञातवान् यत् सः कल्पवृक्षः आसीत् इति। अतीव तृषितः जातः सः मनसि चिन्तितवान् यत् इदानीं पातुं नारिकेलजलं यदि प्राप्तं स्यात् उत्तमं स्यात् इति। सः यथा चिन्तितवान् अनुक्षणं तत् उपस्थितमेव अभवत्। सन्तोषेण तत् जलं पीतवान्। किञ्चित् कालानन्तरं बुभुक्षितः सः चिन्तितवान् यत् इदानीं मृष्टान्नभोजनं यदि लभ्येत तर्हि उत्तमं भवेत् इति। अहो आश्चर्यं, तदपि पुरतः उपस्थितमेव। बुभुक्षया सह शीघ्रं शीघ्रं सर्वं खादितवान्। किञ्चित् कालानन्तरं तन्द्रा आगता। सः मनसि एव चिन्तितवान्, इदानीम् एकः मञ्चः, उत्तमा शय्या यदि स्यात् सम्यक् निद्रां कर्तुम् अशक्यम् इति। तदपि उपस्थितमेव। आश्चर्येण सः मञ्चस्य उपरि उपविष्टवान्। पुनः चिन्तितवान् यत् इदानीं काचित् सुन्दरी ताम्बूलं गृहीत्वा यदि समीपे स्यात्
बहु सन्तुष्टा अभविष्यम् इति। सापि उपस्थिता एव। एषः इदानीं चिन्तितवान् यत् किमेतत् मया यद्यद् चिन्तितं भवति सर्वम् उपस्थितं भवति। ओहो, एषा काचित् भूतचेष्टा स्यात्। यदि सः भूतः मम पुरतः आगच्छति, मां खादति, तर्हि मम गतिः का भविष्यति इति। झटिति पुरतः भूतः आगतः एव तं यात्रिकं खादितवान्। सः भूतः अस्ति आशानामकः भूतः। सः सर्वान् नाशयति। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ यही समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए